गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेमि गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेमि गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेमि गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेमि गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेमि गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेमि गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेमि गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेमि गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेमि गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेमि गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं
गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्व
ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं
परब्रह्मरूपं गणेशं भजे मे। गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे। गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे। गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे। गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे। गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे। गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे। गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे। गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे। गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे। गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम्। मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे।
गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यं
कलेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेनु गुणातीतमानं
सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं
परब्रह्मरूपं गणेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजे मे गुणातीतमानं
चिदानन्दरूपम् विदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे गुणातीतमानं चिदानन्दरूपम् विदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे गुणातीतमानं चिदानन्दरूपम् विदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे गुणातीतमानं चिदानन्दरूपम् विदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे गुणातीतमानं चिदानन्दरूपम् विदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे गुणातीतमानं चिदानन्दरूपम् विदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे गुणातीतमानं चिदानन्दरूपम् विदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे गुणातीतमानं चिदानन्दरूपम् विदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे गुणातीतमानं चिदानन्दरूपम् विदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे गुणातीतमानं चिदानन्दरूपम् विदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे गुणातीतमानं चिदानन्दरूपम् विदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं
विधेयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेमि गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेमि गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेमि गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेमि गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेमि गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेमि गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेमि गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेमि गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेमि गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेमि गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजेमि
सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे गुणातीतमानं चिदानन्दरूपं विदाभासकं सर्वदं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं कलेशं भजे मे।